श्रीगुरुभ्यो नमः। लघुशब्देन्दुशेखरः संज्ञा प्रकरणम्। इदानीं लन् सूत्रे अकारः अनुनासिकत्वेन अङ्गीक्रियते। तेन र इति प्रत्याहारस्य सिद्धिः भवति। र इति प्रत्याहारस्य ग्रहणं कुत्र इति पृष्टे उरन्रपरः इत्यत्र र इति तावत् प्रत्याहारः इति अङ्गीकर्तव्यं। तेन किं भवति, ऋकारस्य स्थाने एवं लकारस्य स्थाने यदा अन् प्रवर्तते तदानीं सः अन् रेफपरः लकारपरश्च प्रवर्तते। तेन तवलकारः तवल्कारः इति रूपं सिद्ध्यति इति इतः पूर्वतनकक्ष्यायां प्रतिपादितम्। तेन रप्रत्याहारसिद्धिः अनन्त्यत्वात् पृथगुक्तिः इदं तुल्यास्य सूत्रस्थ कैयटानुरोधेन इति तत् पाठितं। तत्र टिप्पणी विषयः, पादटिप्पणीविषयः अपि पाठितः। परेतु इत्युक्ते एतत् नेच्छन्ति। किं नेच्छन्ति? लण् इत्यत्र लकारोत्तर अकारः अनुनासिकः, अतः उपदेशे जनुनासिक इति सूत्रेण तस्य इत्संज्ञा इति नेच्छन्ति। ते किं वदन्ति? अस्य अनुनासिकत्वे यदि लन् इत्यत्र लकारोत्तर अकारः अनुनासिकः तर्हि यदि अनुनासिकः तर्हि इत्संज्ञा स्यात्। यदि इत्संज्ञा तर्हि र इति प्रत्याहारः सिद्ध्यति। यदि र इति प्रत्याहारः सिद्ध्यति, तादृशप्रत्याहारश्च आचार्यपाणिनेः यदि इष्टः तर्हि अतोल् रान्तस्य इत्यत्र लृ इति सः न वदेत्। अतो रान्तस्य इत्युक्ते एव र इति उरन्रपरः इति सूत्रे र इति यथा प्रत्याहारः तथैव अतो रान्तस्य इत्यत्रापि र इति प्रत्याहारः। तेन र इत्यनेन रेफ रकारयोः ग्रहणम् इति साधयितुं शक्नुयात्। तर्हि रान्तस्य इति लकारोच्चारणं न कुर्यात् आचार्यः, परन्तु कृतवान्। तेन ज्ञायते र इति प्रत्याहारं न इच्छति पाणिनिः। यदि प्रत्याहारं नेच्छति र इति तर्हि तत्र लन् इत्यत्र अकारस्य इत्संज्ञा नास्ति, अनुनासिकसंज्ञा अपि नास्ति। अनुनासिकसंज्ञा किमर्थम्? इत्संज्ञार्थः। इत्संज्ञा किमर्थम् इति पृष्टे प्रत्याहारार्थः। अतोल् रेति सूत्रे पाणिनिः लकारं नोच्चारयेत्, तर्हि प्रत्याहारेणैव निर्वोढुं शक्नुयात् सः। प्रत्याहारेणैव निर्वाहात्। तदनन्तरम् एवञ्च एकः हेतुः रप्रत्याहारखण्डने। द्वितीयः हेतुः किञ्च अस्य इत्संज्ञकत्वे इत्युक्ते अस्य प्रथमम् अनुनासिकत्वं तदनन्तरम् इत्संज्ञकत्वं। यदि अस्य इत्संज्ञा स्यात् तर्हि यत्र यत्र सूत्रे यण् यण् इति निर्दिशति तत्र सर्वत्र सः या या इत्येव निर्दिशेत्। इदानीं र इति न केवलं रप्रत्याहारः, यण् इति यवरट् लन् इति विद्यते। इको यणचि इत्यत्र यकार नकारयोः मेलनेन यन् इति सिद्ध्यति। तेन य् व ऋ ल इति चतुर्णां ग्रहणं भवति। एतन्नापेक्षते। इदानीं यथा रप्रत्याहारः त्वया साधितः तद्वत् यप्रत्याहारं सः साधयितुं शक्नुयात्। यवरट् इत्यस्मात् य्, लण् इत्यत्र लकारोत्तर अ उभयोः मेलनं य, इकः य अचि, इणो यण् इणः य इति स्यात्। इग्यणः सम्प्रसारणम्, इक् यः अथवा इग् यस्य सम्प्रसारणम् इति कथमपि सः वदेत्। यत्र यत्र यण् प्रत्याहारं वदति तत्र सर्वत्र य इति य इति प्रत्याहारेणैव कार्यं सिद्ध्येत्। तथा उक्तवान् वा? न उक्तवान्। एवञ्च समीपे एव अस्ति। पश्यतु, लन् इत्यत्र ल समीपे प्रथमम् अकारः विद्यते। त्वद्रीत्या अनुनासिकसंज्ञः अकारः प्रथमः विद्यते, तदनन्तरमेव लकारः। प्रथमातिक्रमणे महानाभावात्
प्रथमं तावत् अकारेण साकमेव सः प्रत्याहारं कुर्यात् सः तथा न कृतवान् तर्हि यण् इत्येव कृतवान् तेन ज्ञायते अनुनासिकत्वम् इत्संज्ञा च नास्ति इति किञ्च अस्य इत्संज्ञकत्वे बहुषु यण् पदघटितसूत्रेषु अर्धमात्रा लाघवानुरोधेन अनु तत्र फलभेदः नास्ति य इत्युक्ते अपि यवृल इति चतुर्णां ग्रहणं यण् इत्युक्ते अपि चतुर्णां ग्रहणम् एवञ्च फलभेदः नास्ति इति कृत्वा य इति न उक्तवान् यण् इति उक्तवान् इति यदि कश्चन ब्रूयात् तं प्रति एवं वक्तव्यं प्रत्याहारबोध्यवर्णेषु फलभेदः नास्ति परन्तु यण् इति उच्चारणे फलभेदः विद्यते यण् इत्युक्ते कति तत्र यकारस्य अर्धमात्रा यकारोत्तर अकारस्य एकमात्रा तदनन्तरं नकारस्य अर्धमात्रा तर्हि मात्राद्वयं य इत्युक्ते सार्धैकमात्रा एव तर्हि अर्धमात्रा लाघवं तर्हि वस्तुतः उच्चारणलाघवम् इति पश्यामः य इत्येव पाणिनिः उच्चरेत् परन्तु न उच्चारितवान् एवञ्च सः पक्षः नेष्टः तद् उक्तं वा तत् अर्धमात्रा लाघवानुरोधेन यप्रत्याहारेणैव व्यवहरेत् पाणिनिः तथा न कृतवान् किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इति भाष्योक्तस्य तृतीयहेतोः अव्यापकतापत्तिः इदानीम् अन्यत् किञ्चित् पश्यतु माहेश्वरसूत्राणि सन्ति तत्र अयुण् ऋळक् एवोङ् ऐ औच् इति पृथक् पृथक् 14 सूत्राणि सन्ति चतुर्दशसु अपि सूत्रेषु न क ङ च इति अन्ते 14 अनुबन्धाः सन्ति अनुबन्धाः नाम के इति पृष्टे इत्संज्ञकाः अनुबन्धाः इति वयं वदामः परिभाषेन्दुशेखरादिषु एवं विद्यते तदस्तु अन्यथा चिन्तयतु अनुबन्धः नाम कः इत्युक्ते अनुपश्चात् बध्यते इति अनुबन्धः पश्चाद्योजनं तर्हि महेश्वरः शिवः किं कृतवान् ऐ उ इत्येव वक्तुं तस्य इच्छा अन्ते किम् ऐच्छत् सः नकारम् अहं योजयामि अनु पश्चात् बध्यते अयं नकारः तेन किं भवति तेन प्रत्याहारसिद्धिः क्रमेण भवति अतः बध्यते इति अनुबन्धः सः अनुबन्धानाम् उच्चारणं किमर्थम् इति पृष्टे प्रत्याहारार्थम् इति उक्तम् प्रत्याहारार्थम् इत्युक्ते अकार नकारयोः योजनेन अण् प्रत्याहारं हारः सिद्ध्येत् अकार ककारयोः योजनेन अक् प्रत्याहारः सिद्ध्येत् अकार ङकारयोः योजनेन अङ् प्रत्याहारः अकार चकारयोः योजनेन अच् प्रत्याहारः एतदर्थम् अनुबन्धानाम् उपयोगः अस्तु परन्तु अच् इति एकः प्रत्याहारः विद्यते किल तत्र प्रत्याहारे मध्ये नकारः ङकारः ककारः इति एते त्रयः सन्ति त्वया किमुक्तम् अन्त्येन इतासहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति विवरणं कृतं तद् उचितम् अङ्गीकुर्मः तत्र मध्यगानाम् इत्युक्ते एते त्रयः अपि मध्यगाः एव नकारः ककारः ङकारः तर्हि एतेषामपि ग्रहणं भवेत् किल इति प्रश्नः कृतः तदेव प्रत्याहारे अज्ग्रहणेषु प्रत्याहारे अनुबन्धानां कथमज्ग्रहणेषु न इति प्रश्नः आचारादप्रधानत्वात् लोपश्च बलवत्तरः इति उत्तरं प्रश्नः प्रत्याहारे अज्ग्रहणेषु अनुबन्धानां ग्रहणं कथं न इति प्रश्नः
विषयः अयमेव प्रत्याहारेषु विशिष्य अण्ग्रहणेषु अच्ग्रहणम् इत्युक्ते कुत्र उपदेशे जनुनासिक इत् इत्यत्र अच् इति विद्यते अष्टाध्याय्यां तदेव सूत्रं प्रथमम् उपदेशे जनुनासिक इत् हलन्त्यम् अविभक्तौ तुष्माः तर्हि प्रथमम् उपदेशे जनुनासिक इति तस्मिन् प्रकरणे संज्ञा प्रकरणे तावत् उपदेशे अनुनासिकः अच् इत् संज्ञकः स्यात् तर्हि अच् इति निर्दिष्टम् अच् इत्यत्र अकारचकारयोः मध्ये न क ङ इति त्रयः मध्यगाः सन्ति तेषां वस्तुतः ग्रहणं स्यात् तर्हि किं भवति तेषाम् एतेषां त्रयाणामपि अच्त्वं स्यात् यदि एतेषाम् अयून् नकार ककार ङकाराणां यदि अच्त्वं तर्हि नकार ककार ङकारेषु परेषु अपि अच्कार्यं स्यात् तदेव अस्माभिः कौमुद्यां दृष्टम् अनुनासिक इत्यादि निर्देशात् प्रत्याहारेषु तां न ग्रहणम् अनुनासिक इत्यादि निर्देशात् तत्र पश्यतु अनुनासिक अनुनासि सकारोत्तर इकारः उत्तरत्र ककारः अच् प्रत्याहारे ककारः मध्यगः तर्हि अच् इति प्रत्याहारेण तस्य ग्रहणं स्यात् यदि ग्रहणं स्यात् तर्हि सोऽपि अच् स्यात् तर्हि अचि परे यत् कार्यं तत् कार्यं ककारे परेपि स्यात् इति कृत्वा एको एनचिति सूत्रेण आदेशः स्यात् कुत्र सकारोत्तर इकारस्य तस्मात् अनुनासिक तदुत्तरमपि यकारस्य लोपः इत्येवं स्यात् तर्हि अनुनासिक इति उच्चारणं कदापि न सिद्ध्यति परन्तु अनुनासिकम् इति उच्चारयति पाणिनिः तेन सिद्ध्यति अस्य ककारस्य तावत् अच्त्वं नास्ति निर्देशः एव प्रमाणम् इत्युक्ते एवञ्च अत्र किम् उक्तम् आचारात् अप्रधानत्वात् आचारः नाम निर्देशः एव आचारः अप्रधानत्वात् यद्यपि मध्यगत्वं सर्वेषां तुल्यम् इकारोपि मध्यगः उकारोपि मध्यगः ऋकारोपि मध्यगः लकारोपि मध्यगः एते सर्वेपि मध्यगाः तथापि ककारोपि मध्यगः नकारोपि सोऽपि मध्यगः नकारः ककारः ङकारः तथापि एते त्रयः न प्रधानाः एवञ्च अप्रधानत्वात् मध्यगत्वे अपि एतेषां ग्रहणं नास्ति इत्युक्ते अच् इत्यनेन एतेषां त्रयाणां बोधः नास्ति वाच्यत्वं वाच्यकोटो प्रवेशः नास्ति एतेषां त्रयाणाम् एकं कारणं व्यवहारे नास्ति आचारे नास्ति द्वितीयं कारणं प्रधान एते त्रयः प्रधानाः न सन्ति तदनन्तरं ननु मध्यगत्वं तुल्यमेव किल इतरेषाम् इकार उकार ऋकार लकारादीनां यथा वा मध्यगत्वं मध्यगत्वात् हेतोः यथा वा तेषां ग्रहणं तद्वत् मध्यगत्वादेव हेतोः एतेषां त्रयाणामपि ग्रहणं स्यात् अतः अवश्यम् अच् इत्युक्ते इ आ इ उ न ऋ ल क एतेषां ग्रहणं स्यात् इति कश्चन वदति तं प्रति वदति यदि अच् इत्यनेन एतेषां ग्रहणं भवति ग्रहण अनन्तरम् एतेषां लोपः भवति इति वदति लोपश्च बलवत्तरः अच् प्रत्याहारवाच्यत्वेन आ इ उ न ऋ ल क ए ओ ङ ऐ औ इति एते सर्वे इत्युक्ते कति भवेयुः प्रायः न 12 भवेयुः 12 वर्णानाम् उपस्थितिः उपस्थित्यनन्तरं किं भवति सर्वेपि उपस्थिताः तथापि अयं नकारः इत्संज्ञकः किल यदि इत्संज्ञा अस्ति तर्हि लोपः एव ग्रहणानन्तरं लोपः भवतु लोपश्च बलवत्तरः इति उक्तम् एवञ्च प्रश्नः कः अच् इति प्रत्याहारे मध्यगानाम् एतेषां त्रयाणां ग्रहणं न इति पृष्टे एतेषां ग्रहणं नास्ति इत्यत्र हेतुत्रयम् उक्तं तत्र तृतीयः हेतुः तावत् लोपः बलवत्तरः
तर्हि तस्य कः अभिप्रायः? अच् प्रत्याहारे नकारादित्रयाणां ग्रहणं नास्ति. किं कारणं? एतेषां यः लोपः सः लोपः बलवत्तरः. ग्रहणापेक्षया लोपः बलवत्तरः इति उक्तं किल. लोपस्य बलवत्वं तावत्, लोपस्य बलवत्वम् इति वदति किल, लोपः बलवान्. सर्वत्र न लोपः बलवान् इति न्यायः कुत्रचित् अव्याप्तः स्यात्. कुत्र? तदुक्तरीत्या तत्र यण् इत्यत्र यण् इति वदामः. तत्र मध्ये प्रविष्टस्य लोपः न स्यात्. कथमिति वदति. एतत् पश्यतु. किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे, अच् प्रत्याहारे अनुबन्धानां ग्रहणाभावे त्रयः हेतवः उक्ताः. आचाराद् अप्रधानत्वात् लोपश्च बलवत्तरः इति. तत्र तृतीयः भाष्योक्तस्य तृतीयहेतोः अव्यापकता आपत्तिः, अव्यापकत्वं स्यात्. कदा? कदा लन् इत्यत्र लकारोत्र अकारः अनुनासिकः इति एवम् अङ्गीकारे प्रत्याहारे मध्ये प्रविष्टस्य अनुबन्धस्य किमर्थं ग्रहणं न इति पृष्टे लोपः बलीयान् इति उक्तं किल, तत्तावत् न सिद्ध्यति. तर्हि किं भवति? अकारस्य ग्रहणं भवति. इदानीं कस्य अकारस्य? लन् इत्यत्र विद्यमानस्य अकारस्य. इतरेषाम् अकाराणां विषये न. किं कारणं? लन् इत्यत्र विद्यमानः अकारः एव अनुबन्धः. त्वद्रीत्या अनुबन्धः. प्रत्याहारे मध्ये प्रविष्टानाम् अनुबन्धानां किमर्थं ग्रहणं न इति पृष्टे लोपः भवति इति त्वया उक्तं किल, तादृशलोपः न भवति इति सः विवृणोति. कथं? तव लोपस्य बलवत्वेपि हल् प्रत्याहारसिद्धेः प्राक् अच् पदार्थनिष्पत्त्यभावेन. इदानीम् अष्टाध्याय्यां तावत् किमस्ति? उपदेशे जनुनासिक इति सूत्रम् अस्ति. तत्र सूत्रे उपदेशे, उपदेशः नाम कः जानीमः. अनुनासिकः इत्युक्ते अर्थं जानीमः. इत् इत्युक्ते इत् इति काचन संज्ञा विधीयते इति तदपि विधेयत्वेन जानीमः. उपदेशे अनुनासिकः अच् इत्युक्ते अच् नाम कोऽयम् अच् इति अर्थज्ञानं न भवति. इत्युक्ते अच् नाम कः इति अर्थज्ञानं केन भवति इति पृष्टे आदिरन्तेन सहेता इति सूत्रपठन अनन्तरमेव. तर्हि उपदेशे जन्मासिकति इत्यत्र अच् पदार्थज्ञानार्थं वयं किं पठामः? प्रथमं तावत् आदिरन्तेन सहेता सूत्रं पठनीयम् इति तत्र गच्छामः. तत्र आदिपदार्थं जानीमः, अन्त्यपदार्थं जानीमः, सहपदार्थं जानीमः. इता इत्युक्ते इत्पदार्थः कः इति न जानीमः. एवञ्च इत्पदार्थज्ञानार्थम् एतत् प्रकरणं पठनीयं. किं प्रकरणम्? उपदेशे जनुनासिके हलन्त्यम् इत्यादि एतत् सर्वं पठनीयं. तत्र प्रथमं वस्तुतः किमर्थं तत्र वयं गतवन्तः? किमर्थं तत्र गतवन्तः? उपदेशे जनुनासि इति सूत्रे अच् शब्दस्य अर्थं न जानीमः इति कृत्वा एव तत्र गतवन्तः. अच् प्रत्याहारज्ञानार्थं किमर्थम् आदिरन्तेन सहेता इति सूत्रं प्रति गतवन्तः इति पृष्टे अयम् अच् प्रत्याहारः प्रत्याहाररूपः विद्यते. अयम् अच् इति इयं संज्ञा प्रत्याहाररूपा विद्यते. प्रत्याहारबोधनं तावत् आदिरन्तेन सहेता इति तत् पठामः. तत्र इत्संज्ञा अपेक्षते. पुनः तावत् उपदेशे अस्मिन्नेव प्रकरणे इत्संज्ञा विधीयते इति कारणात् यदि एतत् प्रकरणम् आगच्छामः
तत्र उपदेशे इति सूत्रं वयं त्यजामः तदर्थमेव तत्र गतवन्तः अन्येन सूत्रेण अर्थबोधः इत्युक्ते इत् नाम का इति इत् पदार्थज्ञानं भवति वा इति वयं किं द्वितीयसूत्रं पश्यामः तत्र पश्यतु हलन्त्यम् इति विद्यते उपदेशे अन्त्यं हल् इत् स्यात् इदानीं पश्यतु प्रत्याहारार्थं किम् अपेक्षते आदिरन्तेन सहेता इति सूत्रेणेव प्रत्याहारः बोध्यते तत्र सूत्रे प्रत्याहारार्थं किं किम् अपेक्षते तत्र सूत्रे इति पृष्टे आदिः कश्चन अपेक्षते आदिः नाम कः इति वयं ज्ञातुं शक्नुमः तत्र सूत्रं दृष्ट्वा अयम् आदिः इति वक्तुं शक्नुमः अन्त्यः कः इति सूत्रं दृष्ट्वा वक्तुं शक्नुमः परन्तु इत् विद्यते किल इत् इति कः इति न जानीमः इत् इति कः इति ज्ञाते एव प्रत्याहारं कर्तुं शक्नुमः तर्हि किं तर्हि तत्र इत्संज्ञा अयुन् इत्यत्र नकारस्य इत्संज्ञार्थं प्रथमम् इत्संज्ञा स्यात् नकारस्य इत्संज्ञा एवं वदतु एवं चिन्तयतु अत्र अस्माकं प्रधानः विद्यते प्रत्याहारः एव प्रत्याहारकरणार्थम् इत् अपेक्ष्यते इत् च बहुविधः इत् विद्यते अज्रूपः इत् हल् रूपः इत् एवम् इत् बहुविधः अस्ति परन्तु प्रत्याहारकरणसमये कीदृशः इत् अस्माभिः प्रथमम् अपेक्ष्यते इत्युक्ते हल् रूपः इत्येव किं कारणम् अयुन् इत्यत्र तदपि त्यजतु उपदेशे जनुनासिके इत्यत्र अच् इति निर्दिष्टम् अच् इति हलन्तः प्रत्याहारः तर्हि तत्र चकारः विद्यते किल तस्य इत्संज्ञा सिद्ध्येत् चकारश्च हल् एवञ्च इत्संज्ञा अचः अपि भवितुम् अर्हति हलः अपि भवितुम् अर्हति परन्तु अस्मिन् सन्दर्भे हलः या इत्संज्ञक हल् ज्ञानमेव अस्माकम् अपेक्षते अथवा हलः या इत्संज्ञा ताम् इत्संज्ञाम् अधिकृत्य एव अस्माकं ज्ञानम् अपेक्षते एवञ्च एवं वक्तुं शक्नुमः हल् पदार्थज्ञान अनन्तरमेव माहेश्वरसूत्रेषु विद्यमानानाम् अन्त्यानां हलाम् इत्संज्ञा भवति एवञ्च हलन्त्यम् इति सूत्रस्य प्रथमं प्रवृत्तिः स्यात् तदानीमेव अयून् इत्यत्र नकारः कीदृशः सः हल् एवञ्च हल् पदार्थज्ञानम् अत्यन्तं प्रथमम् अपेक्ष्यते कस्मात् प्राक् उपदेशे जनुनासिके इति सूत्रे अच् प्रत्याहार अर्थज्ञानात् प्राक् हल् प्रत्याहारार्थज्ञानं स्यात् हल् नाम कः इति ज्ञाते एव अयून् इत्यत्र नकारः हल् इति निश्चेतुं शक्नुमः नकारः हल् इति निश्चये जाते स च हल् रूपः नकारः अन्त्यः अस्ति इत्यपि निश्चये जाते आ इत्यनेन योगे अण् अच् इत्येवं सिद्ध्येत् तर्हि सर्वं विचार्य यदि वक्तव्यम् अस्मिन् प्रकरणे अच् पदार्थज्ञानापेक्षया हल् पदार्थज्ञानं प्रथमं स्यात् प्रथमं हल् प्रत्याहारः एव सिद्धः ततः परमेव अच् प्रत्याहारः यद्यपि क्रमे अच् इति प्रथमं निर्दिष्टम् उपदेशे तथापि तत्र सत्यं हल् प्रत्याहारः एव प्रथमं निष्पादनीयः एवमस्ति तर्हि हल् प्रत्याहारसिद्धेः प्राक् अच् प्रत्याहारः न सिद्धः किल तर्हि इति हल् प्रत्याहारसाधनं प्रथमं भवतु इदानीं हल् प्रत्याहारस्य अन्योन्याश्रयदोषपरिहाराय अस्माभिः एकः उपायः भट्टोजीदीक्षितैः प्रदर्शितः दृष्टः तत्र प्रथमं हल् इत्युक्ते हल् सूत्रं ग्राह्यं तर्हि हलि अन्त्यं हलन्त्यम् इत्यनेन केवलं लकारस्य इत्संज्ञा तर्हि माहेश्वरसूत्रे विद्यमान हल् इत्यत्र लकारस्य एव इत्संज्ञा तदनन्तरम् आदिरन्तेन सहेता इति सूत्रस्य प्रवृत्तिः
सूत्रसञ्चारेण किं भवति माहेश्वरसूत्रे अन्त्यः इत्संज्ञकः कः इति प्रश्नः अन्त्यः स्यात् इत्संज्ञकः स्यात् अस्मिन् सन्दर्भे एकः एव इत्संज्ञकः अन्त्यश्च विद्यते कः सः लकारः एव एवञ्च तेन सह आदिः वर्णः सहितः स्यात् अत्र आदिः वर्णः तावत् बहुः अस्ति बहवः आदिवर्णाः सन्ति तथापि अस्माकम् अभीष्टः आदिः वर्णः हकारः गृह्यते हयवर्ट् इत्यत्र हकारः तस्य हकारस्य लकाररूप इत्संज्ञकेन अन्तेन साकम् उच्चारणं हल् इति प्रत्याहारसिद्धिः इदानीं हल् प्रत्याहारः सिद्धः किल अस्य कः अर्थः अन्त्येन इता अन्त्येन लकारेण इत्संज्ञकेन सहितः आदिः हकारः मध्यगानां सर्वेषामपि स्वस्य च संज्ञा स्यात् एवं किल अस्मिन् सन्दर्भे हकारस्य लकारस्य च मध्ये के वर्णाः सन्ति इति विमर्शे कृते या य आ व आ ऋ आ ट ल आ न ङ आ म आ न आ न आ एवं सर्वेपि सन्ति इदानीं वयं किं वदामः हकारादिषु अकारः उच्चारणार्थः इति उच्चारणार्थक अकारान् वयं त्यजामः तर्हि किं किम् अवशिष्यन्ते इत्युक्ते ह य व ऋ ल आ तावत् स्यात् त्वद्रीत्या लन् इत्यत्र अकारः उच्चारणार्थः न अपि तु प्रत्याहारार्थः स्यादेव इतरेषां सर्वेषां तावत् निवृत्तिः उच्चारणार्थत्वात् तदनन्तरं हयवरट् इत्यत्र टकारः अवशिष्यते लण् इत्यत्र नकारः अवशिष्यते ञमङ्गणनम् इति मकारः एतेषां कथं वा त्यागः अग्रहणम् इति पृष्टे प्रत्याहारे अज्ग्रहणेषु प्रकृते तावत् हल्ग्रहणेषु इतां कथं न इति पृष्टे आचारात् मध्ये विद्यमानानाम् इत्संज्ञकानां वर्णानां ग्रहणं नास्ति आचारात् एते सर्वेपि इत्संज्ञकाः के हयवर्ट् इत्यत्र टकारः इत्संज्ञकः लण् इत्यत्र नकारः एव इत्संज्ञकः अकारः नास्ति अस्याम् अवस्थायाम् अकारस्य इत्संज्ञा न सिद्धा इदानीं केवलं हल् इति प्रत्याहारः साध्यते अस्माभिः हल् इति प्रत्याहारः साधितः तेन प्रत्याहारेण के वर्णाः ग्राह्याः इति विचारः चलति एतत् सिद्ध्यनन्तरम् अस्य अन्यस्मिन् सूत्रे प्रयोगे कृते एव किं सिद्ध्यति अच्छिति प्रत्याहारः सिद्ध्यति एवं च प्रथमस्तरे तावत् उच्चारणार्थक अकाराणां ग्रहणं न मध्ये निविष्टानाम् अनुबन्धानां तावत् ग्रहणं न आचारः अप्रधानः गृहीतेपि लोपः भवति मध्ये लण् इत्यत्र लकारोत्तरः नकारस्य ग्रहणं न लकारोत्तर अकारः दिम्मराय इति तथैव तिष्ठेत् सः किं कारणं त्वद्रीत्या सः अनुनासिकः अङ्गीकरोमि न परन्तु अस्याम् अवस्थायां तस्य इत्संज्ञा न जाता एवञ्च प्रत्याहारे लोपश्च बलवत्तरः इति उक्तं किल सः अनुबन्धः एव अनुबन्धः नाम पश्चात् सः उपात्तः परन्तु अस्मिन् सन्दर्भे तस्य इत्संज्ञा न जाता वयं पठनकाले इत्संज्ञकाः अनुबन्धाः इति वयं पठामः तादृशचिन्तनं मास्तु इति प्रथमम् उक्तवान् एवञ्च अनुबन्धत्वम् अस्ति इत्संज्ञा नास्ति लोपः न भवति तर्हि त्वया अनुबन्धानां लोपः सदा भवति इति हेतुः उक्तः किल सः हेतुः अत्र अव्याप्तः तर्हि किं भवति
प्रथमस्तरे हल् इत्युक्ते अकारस्य ग्रहणं स्यात् स्यात् एवम् एवञ्च इति यदि अनुनासिकः अकारः पश्यतु यदि कुत्रापि अनुनासिकः अकारः श्रूयते तर्हि अनुनासिक अकारस्य हल्त्वं स्यात् तर्हि हलिपरे यत् कार्यं तत् कार्यम् अनुनासिके परेपि स्यात् एतादृश विद्यते वा आं तत्सर्वं वदामि तादृश अनिष्टं सर्वं सिद्ध्यति इति वदति अवगतं तव लोपस्य बलवत्वे अपि हल् प्रत्याहारसिद्धेः प्राक् अच् पदार्थनिष्पत्त्यभावेन उपदेशे अच् इति वाक्यार्थ अभावेन लन् इति अकारस्य इत्संज्ञालोपयोः अभावेन लन् इति अनुबन्धत्वं विद्यते परन्तु इत्संज्ञा नास्ति लोपः इत्संज्ञाभावात् लोपः अपि नास्ति त्वया किमुक्तम् अनुबन्धानां लोपः अवश्यं स्यात् लोपः नास्ति इदानीं लनित्यकारस्य इत्संज्ञालोपयोः अभावेन प्रत्याहारेषु जातिग्रहणपक्षस्यैव भाष्यकृता सिद्धान्तितत्वेन हल् प्रत्याहारे लनित्यकारप्रवेशे हल् प्रत्याहारे लन् इत्यकारप्रवेशे इत्युक्ते हल् इति प्रत्याहारेण लन् इत्यत्र विद्यमानस्य अकारस्यापि ग्रहणे सिद्धे ग्रहणं सिद्ध्यत्येव किं भवति मास्त्रायस्व मास्त्रायस्व तत्र पश्यतु मा म आ इति अस्ति आ इति तावत् अनुनासिकः तव पक्षे अनुनासिकस्य हल्त्वं विद्यते किल तर्हि मा इत्यत्र म आ विद्यते किल उत्तरत्र विद्यमानः अकारः अनुनासिकः सः हल् इति कृत्वा तत्र हल्त्वम् आश्रित्य पूर्वत्र विद्यमानस्य माम् इत्यत्र मकारस्य अनुस्वारः स्यात् मकारस्य किं स्यात् अनुस्वारः स्यात् इदं मोनुस्वारः इति सूत्रेण हलिपरे मकारस्य अनुस्वारः हल् नास्ति इति पृष्टे नो अयं हल् एव कुत्र अनुनासिके हल्त्वं विद्यते इति स्यात् इति वदति अन्य तद्वदामि तदनन्तरं सः वदति इदानीम् अवगतं वा ननु त्वया असत्यमुच्यते मास्त्रायस्व इत्यत्र मा इति दीर्घ आकारः अनुनासिकः लन् इत्यत्रावत् ह्रस्वः एव आकारः अनुनासिकः एवञ्च हल् इति प्रत्याहारेण हल् इति प्रत्याहारेण हकारस्य ग्रहणं भवति यकारस्य ग्रहणं वकारस्य ग्रहणं रेफस्य ग्रहणं लकारस्य ग्रहणं भवति त्वद्रीत्या अनुनासिक ह्रस्वाकारस्य एव ग्रहणं भवति दीर्घस्य मा इत्यत्र दीर्घ आकारः अनुनासिकः तद्विषये तावत् आपत्तिः कृता सा आपत्तिः अनिष्टा सा आपत्तिः न प्राप्नोति इति पृच्छति तं प्रति वदति पश्यतु प्रत्याहारे जातिपक्षः एव अस्माभिः आश्रियते कथम् इत्युक्ते पश्यतु इदानीं अनुनासिक अनुनासिकभेदेन यवलाः द्विविधाः इति भवति द्विधा इत्येव यवलाः द्विधा तत्र अनुनासिकः यकारः विद्यते कुत्र तद्भवति तत्र विद्वान् लिखति वा विद्वान् लिखति विद्वान् लिखति इति विद्यते विद्वान् लिखति तत्र कः अनुनासिकः लकारः आगच्छति तस्य लकारस्य सः लकारः अनुनासिकलकारः हल् वा न वा हल् एव जानीमः वयं परन्तु माहेश्वरसूत्रे अननुनासिकः एव किल लकारः विद्यते माहेश्वरसूत्रे ये वर्णाः सन्ति ते एव वर्णाः ग्राह्याः इत्युक्ते हयवरट् लन् इत्यत्र
अननुनासिकः एव लन् उपदिष्टः तर्हि हल् इत्युक्ते अननुनासिकस्य एव लकारस्य हल्त्वं स्यात् सानुनासिकस्य लकारस्य हल्त्वं न स्यात् परन्तु शास्त्रे सानुनासिकस्यापि हकारस्य हल्त्वम् इष्टम् एवं तत् कथं सिद्ध्यति इति पृच्छन्ति शिष्याः तदा वदति प्रत्याहारविषये जातिपक्षः एव अस्ति इत्युक्ते हयवरट् इत्यत्र या इत्युक्ते अननुनासिकः यकारः एव तत्र उपदिश्यते अतः अननुनासिकः यकारः एव ग्राह्यः प्रत्याहारवाच्यः इति न माहेश्वरसूत्रेषु यदि य इति उपदिश्यते तदानीं यत्त्वजातिः उपदिश्यते व इत्युक्ते वत्वजातिः यत्त्वजातिः कुत्र अस्ति अनुनासिकयकारे अपि यत्त्वजातिः अस्ति अननुनासिकयकारे अपि यत्त्वजातिः अस्ति एवञ्च मध्यगानाम् इत्युक्ते हल् इत्यत्र हकारलकारयोः मध्यगाः यद्यपि अननुनासिकयकारः अननुनासिकवकारः अननुनासिकलकारः तथापि उपदेशः तावत् जात्युपदेशः क्रियते इति कृत्वा यत्त्वजात्याक्रान्तव्यक्तिः ग्राह्या यत्त्वजातिविशिष्टव्यक्तिः अनुनासिकयकारोपि यत्त्वजातिविशिष्टव्यक्तिः अननुनासिकयकारोपि यत्त्वजातिविशिष्टव्यक्तिः एवञ्च प्रत्याहारेषु जातिपक्षः आद्रियते अतः लण् इत्यत्र आ इति अनुनासिकः विद्यते के अनुनासिकः ह्रस्वाकारः तत्र यद्यपि ह्रस्वाकारः विद्यते तथापि अत्वजातिः एव तत्र उपदिश्यते एवं अत्वजातिविशिष्टव्यक्तयः याः काः अपि स्वीकर्तुं शक्नुवन्ति स्वीकर्तुं शक्यन्ते तर्हि अत्वजात्याक्रान्त आ अपि ग्रहीतुं शक्यते निरनुनासिकः अकारः अपि ग्रहीतुं शक्यते तर्हि 18 अकाराणां ग्रहणं भवति सत्यं तर्हि अत्वविशिष्टाः 18 अपि अकाराः किमिति भवन्ति हल् वर्णाः इति स्वीकर्तुं योग्याः तर्हि प्रकृते मामागस्त्रायस्व इत्यत्र यद्यपि आकारः विद्यते तथापि उपदेशे ह्रस्व आकारस्य अनुनासिकस्य एव इत्संज्ञा इति नास्ति तत्र अनुनासिकत्व 18 मास्तु तत्र विशेष उच्चारात् अनुनासिकत्वविशिष्ट अत्वजात्याक्रान्त व्यक्तयः इत्युक्ते अननुनासिक 9 अकाराः तेषां सर्वेषामपि ग्रहणम् एवञ्च मामागस्त्रायस्य इत्यत्र आकारः अपि कीदृशः हल् इति कृत्वा इति अनुनासिक दीर्घ आकाररूपे हलिपरे माम् इत्यत्र मकारस्य अनुस्वारः स्यात् नैव दुर्वारासा इति वदति प्रत्याहारेषु जाति अतएव पूर्वम् उक्तं प्रत्याहारेषु जातिपक्षस्यैव भाष्यकृता सिद्धान्तितत्वेन हल् प्रत्याहारे लणित्यकारप्रवेशे मामागस्त्रायस्व इत्यत्र अनुनासिकपक्षे इत्यत्र कस्मिन् पक्षे अनुनासिकपक्षे तत्र किं मामांस्त्रायस्व अनुनासिकात् परोनुस्वारः अनुनासिकपक्षे मामागस्त्रायस्व अनुस्वारपक्षे मामांस्त्रायस्व तर्हि अनुनासिकपक्षे मकारस्य किं स्यात् अनुस्वारः स्यात् सः अनुस्वारः अन्यः अनुनासिकात् परोनुस्वारः इति सः अन्यः सोस्तीत्यादौ सुलोपाद्यापत्तिश्च किं सोस्ति इति विद्यते सोस्ति सः अस्ति एवं तत्र हसिच इति सूत्रेण उक्ते इदं गुणे येङ्गिपररूपं न सोस्ति प्रत्ययो लोके इति विद्यते तत्र किम् एतत्तदोः सुलोपः नङि समासे हदि एतत्तदोः एतत्तदोः सुलोपः
अनन्यसमासे हलि हलि इति विद्यते एवम् एतत् शब्दस्य तच्छब्दस्य सुलोपः भवति कदा इत्युक्तौ पश्यतु एतत् तदौ सुलोपः अकोः अनन्समासे हलि एवं हलिपरे एव किल एवं सोऽस्ति इत्यत्र सा सु अस्ति इत्येव अस्ति एवम् आ तावत् कः सः इदानीं तावत् किञ्चित् पूर्वं मया किञ्चित् उक्तं तत्र पुनः परिष्करोमि इत्युक्ते तत्र मया तावत् अनुनासिकत्वविशिष्ट नवानाम् अकाराणाम् इत्युक्तं किल एवं तन्मास्तु तत्र अत्वजातिः उपदिश्यते इति स्वीकृत्य 18 अकाराणामपि ग्रहणम् इति स्वीकुरु एवं तदानीं किं भवति सोऽस्ति इत्यत्र सा सु अस्ति इति विद्यते एवं सा सु अस्ति एतत् तदोः सुलोपः अनञ्समासे हलि इति हलि इति विद्यते एवं हलिपरे एव सुलोपः भवति तत्र किम् उदाहरणं किम् इदं स एषः एतत् तदोः सुलोपो अनञ्समासे सविधिः सविधिः सूत्रे उदाहरणं किमस्ति सविष्णुः सविष्णुः इदानीं हलि विद्यते सा सु सविष्णुः इति आगतम् इदानीं सा सु अस्ति इत्यत्र हल् नास्ति एवम् अत्र किं तत्सूत्रं न प्रवर्तते तर्हि किं भवति तत्र अतोरोरप्लुदात् अप्लुते इति कारणात् किं भवति तत्र उत्वं भवति उत्वे कृते सा उ इति गुणे सो इति भवति तदनन्तरं यङ्गस्पदान्तादति पूर्वकं सोऽस्ति एतदेव इष्टम् अस्माकं परन्तु किं स्यात् इदानीम् आ विद्यते किल तत्र हल्त्वं विद्यते इति कारणात् सुलोपः स्यात् सोऽस्ति इत्यादौ सुलोपापत्तिः सोऽस्ति इत्यत्र सुलोपापत्तिः अन्यत्र अन्यस्य यस्य कस्यापि आपत्तिः तत्सर्वं त्वया एव ऊह्यं सोऽस्ति इत्यादौ सुलोपादि आपत्तिश्च अत एव प्रत्याहारेऽनुबन्धानां कथम् अद्ग्रहणेषु न इत्यनेन तस्य अर्थं विवृणु प्रत्याहारे प्रत्याहारे इत्युक्ते वयं किम् उक्तवन्तः अच् अण् इत्यादि प्रत्याहारे इति उक्तवन्तः नागेशः प्रत्याहारे इत्युक्ते वर्णसमाम्नाये इत्यर्थः वर्णसमाम्नायः अयोन् ऋलक् एवम् इत्येतत् सर्वं किमित्युच्यते प्रत्याहारः इति उच्यते प्रत्याहारे वर्णसमाम्नाये ये अनुबन्धाः क्रियन्ते प्रत्याहारे वर्णसमाम्नाये ये सन्ति के सन्ति अनुबन्धाः सन्ति के ते न क इति एते सन्ति एते अनुबन्धाः ते तावत् क्रियन्ते इत्युक्ते तत्र ते उपादीयन्ते पश्चात् बध्यन्ते ते किमर्थम् अनुबन्धाः क्रियन्ते प्रत्याहारेऽनुबन्धानां कथम् अज्ग्रहणेषु इति अस्ति अच् ग्रहणं नाम अच् प्रत्याहारः अच् इत्यस्य बहुवचनम् अक्षु इति अचि अचोः अक्षु एवञ्च अक्षु नाम अच् बोधकसूत्रेषु अच् बोधकसूत्राणि कानि तत्र इको यणचि अच् बोधकसूत्रं तत् अचि इति विद्यते किल अतः अच् बोधकसूत्रम् ऊकालोज्झस्वदीर्घप्लुतः अच् बोधकसूत्रम् इति एतेषु सूत्रेषु एतानि सूत्राणि अच् बोधकसूत्राणि अच् बोधकसूत्रेषु ये अनुबन्धाः सन्ति प्रत्याहारार्थाः अनुबन्धाः ये सन्ति तेषां कुत्र अयून् इत्यत्र नकारः ऋलक् इत्यत्र ककारः इति एतेषाम् अच्ग्रहणेन ग्रहणं कस्मात् न अच्ग्रहणेन कस्मात् ग्रहणं न इत्यर्थकेन इत्यर्थकं किम् प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इत्यनेन
इत्यनेन पद्येन इति स्वीकरोमि प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इति पद्यम् अस्य च पद्यस्य कः अर्थः एतत् सर्वम् अर्थः इदानीम् एतावत्पर्यन्तं तदेव इत्यर्थकेन प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इत्यनेन का कृता शङ्का कृता कुतो नास्ति इयं च शङ्का कुत्र कृता इति पश्य पद्ये अच् प्रत्याहारविषये एव शङ्का कृता हल् प्रत्याहारविषये हल् प्रत्याहारविषये शङ्का न कृता अच् प्रत्याहारविषये एव कृता अत एव प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इत्यनेन प्रत्याहारे वर्णसमाम्नाये एव तत्र अच् प्रत्याहारविषये एव किमर्थं ग्रहणं नास्ति इति पृष्टं लोपश्च बलवत्तरः इति हेतुत्रयं तत्र प्रतिपादितं हल् प्रत्याहारविषये प्रश्नः न कृतः न हल् प्रत्याहारे भाष्ये अयोन् इत्यादि सूत्रचतुष्टय उपादानेनैव अस्य प्रवृत्तिः दर्शिता अयुन् ऋलुक् एवोम् ऐ औच् इति सूत्रचतुष्टयं गृहीत्वा तत्र एव प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इति प्रश्नः आचारादप्रधानत्वात् लोपश्च बलवत्तरः इति उत्तरं च तत् प्रदर्शितम् इति अनन्तरं पश्यामः वा किञ्चित्